शिबिरयम् उशीनरदेशस्य चक्रवर्ती औदार्यस्य एकसंश्रयः एनं परीक्षितुम् इन्द्रः अग्निः च श्येनपारावातवेषधारिणौ अवतरितवन्तः। श्येना प्राणरक्षणकाङ्क्षी कपोतः शिवेः ऊरौ उपेत्य उपविष्टवान् स्वप्राणरक्षां याचितवान् च। क्षत्रधर्म प्रकीर्तितः तदेनं नैवमुञ्चामि मांसमन्यद् ददामि ते ऊनमांसं तवेच्छामि कपोतसमकारकं तेनैव मम स्यात्। तथैव भवतात्कवं तुलायाम् एकत्र पारावातं संस्थाप्य अन्यत्र मम ऊरुमांसमत्कृत्य रक्षितानि। तदा कपोतभारः एव अधिकः। पुनः मांसपिण्डान्तरम् उत्कृत्य ददौ पुनः पुनः एवं वृत्तं। तथापि कपोतः एव गुरुः। तदिदं दृष्ट्वा स्वयं राजा तुलायाम् उपविष्टवान्। तोऽस्मि क्षिप्रातेन्द्र कपोतो रक्षिते यतः त्वां परीक्षितुम् आयातः पुरुहूतोऽस्मि पार्थिव अग्निदेवः कपोतोऽयं साक्षात् विद्य तव औदार्यं प्रसन्नः मम नरेश्वर। ते स्वर्णपूर्ण भविष्यति। शिबिः पात्रे हरिणी निरूपिका पात्रे श्रेयसी।